अथ शिवार्चनविधिः। हस्ते पुष्पं गृहीत्वा ध्यानं कुर्यात्। ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः। बाहुभ्यां वतते नमः। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवरा भीत्यहस्तं प्रसन्नं पद्मासीनं समन्तास्तुतममुरगणैर्व्याघ्रकीर्तिं वशानां विश्वाद्यं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रां त्रिनेत्रम्। ॐ भूर्भुवः स्वः श्रीभवानी शङ्करदेवताभ्यो नमः। ध्यानं समर्पयामि। अथ आवाहनम्। हरिः ॐ ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपातः स भूमिगुं सर्वतिष्ठित्वात्यतिष्ठदशाङ्गुलम्। ॐ भूर्भुवः स्वः श्रीभवानी शङ्करदेवताभ्यो नमः। आवाहनं समर्पयामि। अथ आसनम्। हरिः ॐ ॐ पुरुष एवैदग्गुं सर्वं जलभूतं यच्च भाव्यम् उतामृतत्वशेषानो जदन्नेनातिरोहति। ॐ भूर्भुवः स्वः श्रीभवानी शङ्करदेवताभ्यो नमः। आसनं समर्पयामि। अथ पाद्य। हरिः ॐ एतावानस्य महिमातो जायाश्च पूरुकः पादौश्च विश्वाभूतानि त्रिपादश्यामृतं दिवि। ॐ भूर्भुवः स्वः श्रीभवानी शङ्करदेवताभ्यो नमः। पाद्यं समर्पयामि। अथ अर्घ्यम्। हरिः ॐ ॐ त्रिपादोर्व उदयत्पुरुषः पादौश्रेयः भवत पुनः ततो विक्मन्वक्रामशासनानसने अभि। हरिः ॐ ॐ भूर्भुवः स्वः श्रीभवानी शङ्करदेवताभ्यो नमः। अर्घ्यं समर्पयामि। अथ आचमनीयम्। हरिः ॐ ॐ ततो विराट जायत विराजो अधिपूरुषः स जातो अत्यरिचद पश्चात् भूमिमथो पुरः। ॐ भूर्भुवः स्वः श्रीभवानी शङ्करदेवताभ्यो नमः। आचमनीयं समर्पयामि। अथ स्नानम्। हरिः ॐ ॐ तस्माद्यज्ञः सर्वहुतः संभृतं बृहदाज्यं पशुस्तांश्चक्रे वायुव्यानारण्या ग्राम्याश्च ये। हरिः ॐ स्व ॐ भूर्भुवः स्वः श्रीभवानी शङ्करदेवताभ्यो नमः। स्नानं समर्पयामि। अथ पञ्चामृतस्नानम्। हरिः ॐ ॐ पञ्चनद्यः सरस्वतीमपि यन्ति सुस्रोतसः सरस्वती तु पञ्चधासो देशे भवशरित। ॐ भूर्भुवः स्वः श्रीभवानी शङ्करदेवताभ्यो नमः। पञ्चामृतस्नानं समर्पयामि। अथ गन्धोदकस्नानम्। हरिः ॐ ॐ गन्धद्वारां दुराधर्षां नित्यपुष्टां करीषणीम् ऐश्वर्यं सर्वभूतानां तामिहोपं वये श्रिया। ॐ भूर्भुवः स्वः श्रीभवानी शङ्करदेवताभ्यो नमः। गन्धोदकस्नानं समर्पयामि। अथ ऊर्ध्वोर्तकस्नानम्। हरिः ॐ अग्गुं सुनाते अग्गुं सुः पृच्छन्तां परुखा परुः गन्धस्ते सोममवधूमदाय रसो अच्युतः। ॐ भूर्भुवः स्वः श्रीभवानी शङ्करदेवताभ्यो नमः। ऊर्ध्वोर्तकस्नानं समर्पयामि। तदन्ते शुद्धोदकस्नानम्। शुद्धोदकस्नानान्ते आचमनीयं समर्पयामि। पञ्चामृतस्नानपूजाम्। ॐ भूर्भुवः स्वः
श्रीभवानी शङ्करदेवताभ्यो नमः। वस्त्रोपवस्त्रार्थे यज्ञोपवीतार्थे च अक्षतानं समर्पयामि। गन्धं नानापरिमलसौभाग्यद्रव्याणि ऋतुकालोद्भवपुष्पाणि बिल्वपत्राणि च समर्पयामि। धूपम् आग्रापयामि, दीपकं दर्शयामि। शर्करोपहारनैवेद्यं हस्तप्रक्षालनं मुखप्रक्षालनं करोद्वर्तनार्थे चन्दनं मुखवासार्थे पुङ्गीफलताम्बूलं हिरण्यमुद्रादक्षिणां कर्पूरार्तिक्य प्रदक्षिणां मन्त्रपुष्पयुक्तं नमस्कारं विशेषार्घं प्रार्थनां च समर्पयामि। साम्ब सदाशिवाय नमः। महामृत्युञ्जयाय नमः। अथ अर्पणम् अनेन पञ्चामृतादिष्णाङ्गपूजनकृतेन श्रीभवानी शङ्करदेवताः प्रीयतां नमः। निर्माल्यम् उत्तरे विसृज्य पुनश्च गन्धाक्षतपुष्पाणिं समर्पयामि। श्रीशाम्ब सदाशिवाय नमः। श्रीमहाकालेश्वर भगवान की जय। श्रीमनकामनेश्वर भगवान की जय। श्रीओंकारेश्वर भगवान की जय। नमः।